इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमंत्री नरेंद्र मोदी स्वकीयायाः पञ्चराष्ट्रिययात्रायाः तृतीये चरणे अर्जेंटीना देशस्य राजधानीं ब्यूनस ऐरेस इति नगरं सम्प्राप्तवान्। तत्र द्विपाक्षिक योजनाबद्ध सहभागित्वं सुदृढं कर्तुम् अद्य सायंकाले प्रतिनिधिस्तरीय वार्ता च भविष्यति। भारतं त्रिनिदाद एंड टोबैगो इत्यनेन सह 6 सन्धिपत्रेषु हस्ताक्षरं करोति, येन आधारभूत संरचनायाः औषधनिर्माणादि च सहितम् अनेकेषु क्षेत्रेषु सहकारः वर्धिष्यते। वाणिज्योद्योगमन्त्री पीयूषगोयलः उक्तवान् यत् 47,200 यावत् राष्ट्रं $4 ट्रिलियन अर्थव्यवस्थातः $32 ट्रिलियन अर्थव्यवस्थां प्रति परिवर्तयितुं भारतस्य नीतयः व्यूहात्मकरूपेण संरचिताः सन्तीति। अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्पः स्वकीयम् ऐतिहासिकं वन बिग ब्यूटिफुल बिल इति नीतिविधेयकं विधित्वेन हस्ताक्षरितवान्, येन करह्रासस्य व्यवस्था रक्षाव्ययं च वर्धितम्। अन्ते क्रीडावार्तासु अद्य बेइजिंग नगरे अस्य वर्षस्य एशियन चैंपियनशिप इति क्रीडायां भारतीय पैरा आर्चर्स इति शरसन्धानक्रीडकाः स्वर्णपदकद्वयं प्राप्तवन्तः। अपि च किदाम्बी श्रीकान्तः केनडा ओपन सुपर 300 इति बैडमिंटन प्रतियोगितायाः पुरुषाणाम् एकलस्पर्धायाम् उपान्त्यचक्रं प्रविष्टवान्। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः स्वस्याः पञ्चराष्ट्रिययात्रायाः तृतीये चरणे अर्जेंटीना देशस्य राजधानीं ब्यूनस ऐरेस नगरं प्राप्तवान्, यस्योद्देश्यं ग्लोबल साउथ इत्यनेन सह भारतस्य सम्बन्धं सुदृढं करणमस्ति। अर्जेंटीना देशस्य राजधानीम् आगत्य विशिष्टेन शास्त्रीय नृत्यप्रदर्शनेन भारतीय समुदायेन तस्य स्वागतं कृतम्। व्यूहात्मक सहभागित्वं सुदृढं कर्तुम् उभयदेशयोः मध्ये सहयोगस्य नूतनान् मार्गान् उद्घाटयितुं च अद्य सायंकाले प्रधानमन्त्रिणः प्रतिनिधिस्तरीय वार्तालापः भविष्यति। प्रधानमंत्री मोदी गतसायं पोर्ट ऑफ स्पेन नगरस्य प्रतिष्ठित रेड हाउस इत्यत्र स्वस्य ट्रिनिडैड टोबैगो समकक्षीयेण कमला प्रसाद बिसेसर इत्यनया सह विस्तृतं वार्तालापं कृतवान्। वार्तायाः अनन्तरं देशद्वयेन आधारभूत संरचनायाः औषधनिर्माणादि सहितम् अनेकेषु क्षेत्रेषु सहकारं वर्धयितुं 6 सन्धिपत्रेषु हस्ताक्षराणि कृतानि। प्रधानमंत्री मोदी ट्रिनिडाड एंड टोबैगो इत्यस्य संसदः संयुक्त सम्मेलनमपि सम्बोधितवान्। अस्मिन् अवसरे भाषणं कुर्वन् श्री मोदी अवदत् यत् ग्लोबल साउथ इत्यस्मै उच्चस्तरीयं योग्यस्थानं च दातुं भारतं स्वसहभागिभिः सह कार्यं करिष्यतीति। In times of disaster, we have responded swiftly with aid, relief and solidarity. Our development partnerships are demand-driven, respectful and without conditions. Distinguished members, it is time for us to work together to give the Global South its rightful seat at the right table. प्रधानमंत्री नरेंद्र मोदी अस्मिन् मासे 6-7 दिनाङ्कयोः ब्राजील देशस्य रियो डी जनेरो नगरे ब्रिक्स शिखर सम्मेलने भागं ग्रहीष्यति। प्रायः 6 दशकेषु भारतीय प्रधानमन्त्रिणः ब्राजील देशस्य एषा प्रथमा यात्रा भविष्यति। भ्रमणकाले श्री मोदी ब्राजील देशस्य राष्ट्रपतिना लुइस इनासियो लुला डा सिल्वा इत्यनेन सह अन्यैः वैश्विक नेतृभिश्च सह वार्तालापं करिष्यति। भारतस्य नीतयः व्यूहात्मकरूपेण संरचिताः सन्ति, येन 47,200 यावत् राष्ट्रं $4 ट्रिलियन इत्यतः $32 ट्रिलियन मितायाम् अर्थव्यवस्थायां परिवर्तयिष्यतीति वाणिज्योद्योगमन्त्री श्री पीयूषगोयलः अवदत्। श्री गोयलः अद्य बेंगलुरुनगरे आयोजिते IIT मद्रास इत्यस्य संगम 25,200 ग्लोबल इनोवेशन एंड एलुमनीति शिखर सम्मेलने प्रवदन् आसीत्।
सूचना प्रसारण संसदीय कार्य राज्यमन्त्री एल मुरुगन इत्येषः अवदत् यत् देशस्य सामान्यजनान् उत्तमचिकित्सासुविधाः प्रदातुं आयुष्मान भारत योजना अतीव लाभप्रदा अस्तीति अद्य तिरुवनन्तपुरम नगरे श्री उत्थ्राडोम तिरुनाल आयुर्विज्ञान संस्थानस्य 14 दीक्षान्त समारोहम् उद्घाटयन् सः उक्तवान् यत् देशे चिकित्सा महाविद्यालयानां संख्या गत 10 वर्षेषु द्विगुणाधिक्येन प्रायः वर्धिता अस्ति। सः अवदत् यत् भारते स्वास्थ्य व्यवस्था अन्ताराष्ट्रिय मानकानुरूपं च अस्तीति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अद्य गुजरातस्य आनन्दनगरे देशस्य प्रथम सहकारिता विश्वविद्यालयत्वेन त्रिभुवन सहकारी विश्वविद्यालयस्य शिलान्यासं कृतवान्। कार्यक्रमावसरे श्री शाहः अवदत् यत् गत 4 वर्षेषु सहकार मन्त्रालयेन 60 नूतनानि उपक्रमाणि प्रारब्धानि। सहकार मन्त्रालयस्य स्थापना कोटिशः निर्धनानां ग्रामीणानां च जीवने आशां जनयितुम् अभवदिति। देश के प्रधानमंत्री नरेंद्र मोदी जी ने तय किया कि करोड़ों गरीब, करोड़ों ग्रामीण, उनके जीवन में आशा का संचार, उनकी आर्थिक समृद्धि के लिए देश में सहकारिता मंत्रालय की स्थापना की जाए। उसके बाद सहकारिता मंत्रालय ने राष्ट्रीय स्तर पर केंद्र में एक अलग मंत्रालय की स्थापना हुई। एतदतिरिच्य अयं विश्वविद्यालयः न केवलं सहकारिणः कर्मचारिणः अपितु त्रिभुवन भाई इति सदृशाः समर्पिताः सहकारनेतारः अपि सज्जीकर्तुं शक्नोति, ये सहकारिक्षेत्रस्य अध्ययनं कृत्वा नेतृत्वं च करिष्यन्तीति श्री शाहः अवदत्। आज जो हम करने जा रहे त्रिभुवन सहकारी यूनिवर्सिटी का शिलान्यास करने जा रहे हैं, वो सहकारिता क्षेत्र को मजबूत करने के लिए सारी की सारी कमियों की पूर्ति करने वाला ये एकमात्र इनिशिएटिव है। कार्यक्रमावधौ श्री शाहः सहकार मन्त्रालयस्य तथा एनसीईआरटी इत्यस्य सहयोगेन विश्वविद्यालयीय छात्रेभ्यः निर्मितस्य सहकारस्य विषये विशेषस्य द्विभाषीयस्य मॉड्यूल इत्यस्य अनावरणमपि अकरोत्। संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन वन बिग ब्यूटिफुल विल इति नाम्ना प्रसिद्धं स्वस्य ऐतिहासिकं नीतिविधेयकं विधिरूपेण हस्ताक्षरितम्। विधिरयं राष्ट्रपति ट्रम्प इत्यस्य कार्यसूच्याः प्रमुखान् भागान् प्रवर्तयति, यथा करह्रासः, रक्षाव्ययाभिवर्धनम्, अप्रवासिनः दमनं चेति। व्हाइट हाउस इत्यत्र आयोजितः हस्ताक्षरकार्यक्रमः ह्यः वाशिंगटन डीसी इत्यत्र स्वातन्त्र्यदिवसस्योत्सवेन सह सम्बद्धः आसीत्। उत्तराखण्ड राज्ये मुख्यमन्त्री पुष्कर सिंह धामी इत्येषः अद्य चम्पावत मण्डलस्य टनकपुर नगरात् कैलास मानसरोवर यात्रायाः प्रथमसमूहं ध्वजप्रदर्शनपूर्वकं प्रेषितवान्। देहल्याः प्रस्थितः समूहः ह्यः सायंकाले टनकपुरमिति प्रथमस्थानं प्राप्नोत्। अस्मिन् समूहे गुजरात, दिल्ली, राजस्थान, महाराष्ट्र, उत्तर प्रदेश, पश्चिम बंगाल, तेलंगाना, छत्तीसगढ़ादिभ्यः प्रायः 50 तीर्थयात्रिणः सन्ति। अवसरेऽस्मिन् मुख्यमंत्री अवदत् यत् तीर्थयात्रिकाणां सुरक्षायै सौख्याय च सर्वाः व्यवस्थाः कृताः सन्तीति। टनकपुर से ये यात्रा आज आगे निकल गई और कल रात्रि को ही श्रद्धालु जो कैलाश दर्शन के लिए जा रहे थे उनका दल आ गया था और यहाँ रात्रि को विश्राम करके आगे निकला है। सभी व्यवस्थाएं पूरी तरह से की गई हैं यात्रियों की सुरक्षा के लिए, उनकी यात्रा अच्छी हो। मौसम की चुनौती भी बनी रहती है, भूस्खलन के रास्ते भी हैं, लेकिन उसके बाद पूरा कुमाऊं मंडल विकास निगम के द्वारा जो हमारा वो सभी सुविधाएं कैलाश यात्रियों के लिए की गई हैं, उनकी यात्रा अच्छी होगी। अद्य बेइजिंग नगरे अस्य वर्षस्य एशियन चैंपियनशिप इति क्रीडायां भारतीय पैरा आर्चर्स इति शरसन्धानक्रीडकाः स्वर्णपदकद्वयं प्राप्तवन्तः। बैडमिंटन क्रीडायां भारतस्य किदाम्बी श्रीकान्तः कैनडा ओपन सुपर 300 इति बैडमिंटन प्रतियोगितायाः पुरुष एकलस्य उपान्त्यचक्रं प्राविशत्। श्रीकान्तः अद्य रात्रौ अन्तिमस्पर्धायां स्थानं प्राप्तुं जापानदेशस्य केंटा निशिमोतो इत्यनेन सह क्रीडिष्यति इति वार्ताः।